पराक्रमोत्साहमनस्विनां च सुरासुराणामपि दुर्जयेन त्वया मनोनन्दन नैरृतानां युद्धाय निर्नाशयितुं न युक्तं हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु मनस्विन शस्त्रभृतां वरिष्ठाः कोपप्रशस्त सुभृताश्च योधाः। तदेकदेशेन बलस्य तावत् केचित् तवादेशकृतोद्ययान्तो तौ राजपुत्रावुपगृह्य मूढौ परेषु ते भावयितुं प्रभावम् निशाचराणामधिपोऽनुजस्य विभीषणस्योत्तमवाक्यमिष्टं जग्राहबुद्ध्या सुरलोकशत्रुर्महाबलो राक्षसराजमुख्यः। इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे द्विपञ्चाशः सर्गः। त्रिपञ्चाशः सर्गः। तस्य तद्वचनं श्रुत्वा दशग्रीवो महात्मनः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत्। सम्यगुक्तं हि भवता दूतवध्यविगर्हिता अवश्यं तु वधायान्यः क्रियतामस्य निग्रहः। कपीनां किल लाङ्गूलम् इष्टं भवति भूषणं तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु। ततः पश्यन्त्वं दीनम् अङ्गवैरूप्यकर्षितं स्वमित्रज्ञातयः सर्वे बान्धवा सुहृज्जनाः। आज्ञापयत् राक्षसेन्द्रः पुरं सर्वं सचत्वरं लाङ्गूलेन प्रदीप्तेन रक्षोभिपरिणीयताम्। तस्य तद्वचनं श्रुत्वा राक्षसा कोपकर्कशाः वेष्टन्ते तस्य लाङ्गूलं जीर्णैकार्पासिकैपटैः। संवेष्ट्यमाने लाङ्गूले व्यवर्धत महाकपिः शुष्कमिन्धनमासाद्य वनेष्विव उदाशनं तैलेन परिषिच्याथ तेऽग्निं तत्रोपपादयन् लाङ्गूलेन प्रदीप्तेन राक्षसां स्थानताडयत्। रोषामर्षपरीतात्मा बालसूर्यसमाननः स भूय सङ्गतै क्रूरै राक्षसैर्हरिपुङ्गवः। सहस्त्री बालवृद्धाश्च जग्मुप्रीतिं निशाचराः निबद्ध कृतवान् वीर तत्कालसदृशीमतिं कामं खलु न मे शक्ता निबद्धस्यापि राक्षसाः। चित्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः।